श्रीमत्पयोनिधि निकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम् ब्रह्मेन्द्र रुद्र मरुदर्क किरीटकोटि संघट्टिताङ्घ्रि कमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारदावदहनाकुल भीकरोरु ज्वालावलीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रजशोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारकूपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलार्तिनाश प्राणप्रयाण भवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसर्पविषदिग्धमहोग्रतीव्र दंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाब्धिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारवृक्षमघबीजमनन्तकर्म शाखायुतम् कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितम् पतितो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसागरविशालकराळकाल नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनिचयोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसागरनिमज्जनमुह्यमानम् दीनम् विलोकय विभो करुणानिधे माम् प्रह्लादखेदपरिहार परावतार लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रवरार्दितस्य आर्तस्य मत्सरनिदाघसुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनम् परवशम् चकितम् दयाळो लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मीपते कमलनाभ सुरेश विष्णो वैकुण्ठ कृष्ण मधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम् एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयपद्मचिह्नम् लक्ष्मी नृसिंह मम देहि करावलम्बम् अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लादनारद पराशर पुण्डरीक व्यासादिभागवत पुङ्गवहृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्
లక్ష్మీ నృసింహచరణాబ్జ మధువ్రతేన స్తోత్రం కృతం శుభకరం భువి శంకరేణ ఏతత్ పఠంతి మనుజా హరిభక్తియుక్తాః తే యాంతి తత్పద సరోజమఖండ రూపం ఇతి శ్రీమచ్చంకర భగవత్పాదకృతం లక్ష్మీ నృసింహ కరుణారస స్తోత్రం సంపూర్ణం.